श्री परमात्मने नमः। ओम श्री गुरुभ्यो नमः। ओम श्रीभ्यो नमः। ओम अत्र अस्माभिः काशिकायाः मूलमात्रस्य अध्ययनं करिष्यते। अपि च तेनैव सह सूत्रक्रमेण अस्माभिः महाभाष्यस्य अपि अध्ययनं क्रियते। पुनः काशिकायाः प्रारम्भे श्लोकत्रयम् आचार्येण अत्र निबद्धं कृतं। तेषां पारायणपूर्वकं पुनः अथ शब्दानुशासनमिति सूत्रं प्रारप्स्यते अस्माभिः। प्रथमः श्लोकः वर्तते वृत्तौ भाष्ये तथा धातु नाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसंग्रहः। अर्थः ज्ञायते। वृत्तिग्रन्थाः सन्ति। पूर्वं बहुभिः आचार्यैः अष्टाध्याय्याः विविधाः वृत्तयः प्रोक्ताः। तेषु वृत्तिषु यथा न्यासकारेण उक्तं चुल्ली भट्टी नल्लूरादि विरचिताः वृत्तयः सन्ति। पाणिनिप्रणीतानां सूत्राणां विवरणमेव वृत्तिरिति उच्यते। पुनः तत्तद्वृत्तिग्रन्थेषु तासु वृत्तिषु तत्तद्वृत्तिग्रन्थेषु अपि च भाष्ये महाभाष्ये तथा धातूनाम पारायणादिषु तथैव धातुपारायणग्रन्थाः सन्ति, नामपारायणग्रन्थाः सन्ति। तत्र विप्रकीर्णस्य तन्त्रस्य तत्र इतस्ततः सर्वत्र विस्तृतस्य नामपारायणग्रन्थाः यथा गणपाठादयः सन्ति, धातुपारायणं ग्रन्थाः यथा धातुपाठः वर्तते, अपि च वृत्तिः वर्तते, धातुवृत्तिः वर्तते। पुनः एतेषु सर्वेष्वपि ग्रन्थेषु विकीर्णस्य तन्त्रस्य विस्तृतस्य तन्त्रस्य अर्थात् सिद्धान्तस्य क्रियते सारसंग्रहः। अत्र काशिकावृत्तौ सारसंग्रहः क्रियते, सारमात्रं सङ्गृह्यते। इष्ट्युपसङ्ख्यानवति शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिर्वृत्तिरियं काशिका नाम। काशिकावृत्तेः किं वैशिष्ट्यं वर्तते अस्मिन् विषये पुनः अत्र बोध्यते। इष्टि उपसङ्ख्यानवति काशिकावृत्तौ इष्टिवाक्यानां संग्रहणं वर्तते। सूत्रेण असंगृहीतं लक्ष्यं येन संगृह्यते तद् उपलक्षणम् इष्ट्युपसंख्यानग्रहणं वर्तते। अर्थात् काशिकावृत्तौ मध्ये मध्ये वाक्यानि प्राप्यन्ते येषाम् अन्ते इष्यते अथवा एवं उपसंख्यायते अथवा एवं वक्तव्यम् एतादृशाः शब्दाः प्रयुज्यन्ते। एतादृशानि वाक्यानि काशिकावृत्तौ सन्ति। पुनः सूत्रैः असंगृहीतमपि लक्ष्यं येन वाक्येन संगृह्यते तद् उपलक्षणमत्र इष्ट्युपसंख्यानग्रहणं वर्तते। अपि च इष्टिवाक्यानि च उपसंख्यानवाक्यानि च यत्र वर्तन्ते तादृशी एषा काशिकावृत्ति वर्तते। इष्टिवती अपि च उपसंख्यानवती। शुद्धगणा अर्थात् गणानां कालक्रमेण
पाठभेदः कश्चित् संजातः, क्वचिच्च अशुद्धतापि संजाता, परस्परगणयोः मेलनमपि क्वचित् संजातमासीत् कालक्रमेण। तर्हि पुनः काशिकाकारेण एतादृशः प्रयासः कृतः यद् गणपाठः अपि शुद्धः स्यात्। काशिकावृत्तौ अपि यतः सूत्राणामेव व्याख्यानं वर्तते, अपि च सूत्रेषु गणाः प्रयुक्ताः एव आचार्येण पाणिनिना, पुनः तेषां गणानामपि शोधनं यथामति यथाशक्यं कृतम् अस्ति आचार्येण इति कृत्वा उच्यते एषा काशिका वृत्ति शुद्धगणा वर्तते। शुद्धाः गणाः यत्र सा शुद्धगणा काशिका वृत्ति। तथैव अग्रे उच्यते विवृतगूढसूत्रार्था। अस्यां वृत्तौ गूढाः सूत्रार्थाः ये सन्ति, सूत्राणि यत्र केचन योगाः अत्र एतादृशाः अपि सन्ति ये अतीव सरलाः एव, बालकाः अपि सारल्येन ज्ञातुमर्हन्ति। परं कानिचन सूत्राणि एतादृशानि अपि वर्तन्ते येषाम् अर्थगाम्भीर्यं वर्तते। पुनः यत्र यत्र एतादृशी स्थितिः वर्तते, यत्र सूत्रार्थः बहु गूढः वर्तते, तादृशस्य गूढसूत्रार्थस्य अपि अत्र काशिकावृत्तौ विवरणं कृतम् अस्ति इति कृत्वा उक्तं विवृतगूढसूत्रार्था एषा वृत्ति। विवृतः गूढसूत्रार्थः यत्र सा विवृतगूढसूत्रार्था काशिका वृत्तिः। अपि च व्युत्पन्नरूपसिद्धिर् काशिकावृत्तौ यत्र यत्र आवश्यकमस्ति तत्र तत्र शब्दानां रूपाणां सिद्धिरपि कृता वर्तते। व्युत्पन्नानां शब्दरूपाणां सिद्धिर्यस्यां सा व्युत्पन्नरूपसिद्धिः काशिका वृत्तिः। अर्थात् उदाहरणमण्डिता अस्ति। उदाहरणानि तु अत्र काशिकायां वर्तन्ते एव। अपि च सिद्धि इति शब्दस्य अर्थः यदि प्रसिद्धिः क्रियते तर्हि उदाहरणमण्डिता इति अर्थो भविष्यति अस्य शब्दस्य। सिद्धिशब्दस्य कः अर्थः गृह्यते यदि प्रसिद्धिः, व्युत्पन्नानां शब्दरूपाणां प्रसिद्धिः। अत्र व्युत्पन्नशब्दाः के सन्ति, अव्युत्पन्नशब्दाः के सन्ति इति वयं विजानीमः। व्युत्पन्नाः येषां व्युत्पत्तिः क्रियते, येषां तु व्युत्पत्तिः नैव क्रियते ते अव्युत्पन्नाः शब्दाः। पुनः व्युत्पन्नानां शब्दरूपाणां सिद्धिः प्रसिद्धिः यस्यां वृत्तौ सा व्युत्पन्नरूपसिद्धिः काशिका वृत्तिः। अर्थात् उदाहरणमण्डिता। अथवा द्वितीयः अपि अर्थः वर्तते। द्वितीयः अर्थः कः? दुर्निरूपेषु पदेषु क्वचित् प्रक्रिया अभिधीयते, येषां पदानां सिद्धिर् दुर्निरूपा वर्तते, कठिना वर्तते। पुनः तेषां पदानां सिद्धिप्रक्रिया अपि क्वचित् क्वचित् आचार्येण अस्यां काशिकावृत्तौ निबोध्यते इति कृत्वा उच्यते व्युत्पन्नरूपसिद्धिः। इयं काशिका उदाहृतशब्दरूपं यथा सिद्ध्यति तथा व्युत्पत्तिः क्रियते यस्यां। सम्यक्? उदाहृतशब्दरूपं यथा सिद्ध्यति तथा व्युत्पत्तिः क्रियते यस्यां सा व्युत्पन्नरूपसिद्धिः काशिका। अग्रे काशिका वृत्तिः। वृत्तिशब्दस्य अर्थः तु अस्माभिः प्रागेव दृष्टः। वृत्तिः भवति सूत्राणां विवरणं यस्मिन् ग्रन्थे क्रियते स ग्रन्थः वृत्तिग्रन्थः इति उच्यते। पद्मञ्जरीकारेण एवं बोधितमस्ति, सूत्रार्थप्रधानो ग्रन्थो वृत्तिः। सूत्रार्थप्रधानो ग्रन्थो
वृत्तिः। पुनः पाणिनिप्रणीतानां सूत्राणाम् अपि बह्व्यः वृत्तयः आसन्। यथा उक्तं कुणिप्रभृतिभिः आचार्यैः विरचितं विवरणम् आसीत् पूर्वम्। अद्यत्वे यद्यपि न लभते पुनरपि आसीत् पूर्वं। कुणिप्रभृतिभिः आचार्यैः विरचितं विवरणं, चुल्लीभट्टी नल्लूरादिभिः विरचितं विवरणम्। वृत्तिरयं काशिका नाम। अग्रिमः शब्दः वर्तते काशिका। अस्य ग्रन्थस्य नाम काशिका इति वर्तते। अभिधानं काशिका इति वर्तते। पुनः एषा संज्ञा अस्य ग्रन्थस्य कथं सञ्जाता? तर्हि उच्यते देशतो अभिधानं। देशतो अपि अभिधानं भवति, स्थानवशादपि अभिधानं भवति कदाचित्। यथा यदि अस्माकं विद्यालये आस्था इति नाम्ना बालिकात्रयं वर्तते तर्हि वयं वदामः दिल्ली वाली। ऐसे होता है ना। तर्हि स्थानतः देशतः अपि अभिधानं भवति। यतः एषः ग्रन्थः काशीषु विरचितः इति कृत्वा काशीषु भवा काशिका, काशीषु भवा काशिका, काश्यादिभ्यष्ठञ् ठञ् इति अनेन सूत्रेण ठञ् प्रत्ययो विधीयते काशिका। द्वितीयस्य श्लोकस्य अर्थः सञ्जातः। अत्र अस्य ग्रन्थस्य अभिधानं किमस्ति इति बोधितं। काशिका इति नाम्ना अस्य ग्रन्थस्य प्रसिद्धिः। अपि च अत्र वैशिष्ट्यं किमस्ति तर्हि चतुर्भिः पदैः आचार्येण अस्य ग्रन्थस्य वैशिष्ट्यं बोधितम्। इष्ट्युपसङ्ख्यान्वती एषा वृत्तिः। तथैव शुद्धगणा वर्तते, विवृतगूढसूत्रार्था च वर्तते, अपि च व्युत्पन्नरूपसिद्धिः वर्तते। अस्तु, अग्रिमः श्लोकः। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकार्यम् एतावत् शिष्टः परिकरबन्धः क्रियते अस्य ग्रन्थकारेण। काशिकाकारेण अत्र एवमुच्यते। एषा काशिका वस्तुतः परिपूर्णः वर्तते। व्याकरणस्य शरीरं यावत् भवति तावत् व्याकरणस्य शरीरे यत्किञ्चिदपि आवश्यकं भवति तावत् सुनिश्चितं शास्त्रकार्यम् एतावदेव वर्तते। यत् अस्माभिः अत्र काशिकावृत्तौ निरूपितमस्ति। व्याकरणस्य शरीरं तु एतावदेव वर्तते। परिनिष्ठितशास्त्रकार्यम् अर्थात् सम्पूर्णं शास्त्रकार्यम्। एतावती ही शास्त्रकार्यं परिनितिष्ठति, परिसमाप्यते। जैसे कि पहले बताया ना कि इष्टि उपसंख्यानवती है, ये इष्टियाँ आ गई, उपसंख्यान वाक्य आ गए, वक्तव्य आदि वाक्य आ गए, शुद्ध गण हो गए, सूत्रार्थ आ गए। विवृत गूढ़ सूत्रार्थ है तो सामान्य सूत्रार्थ भी हैं ही, ठीक है। और उदाहरण मंडित है, ये वृत्ति उदाहरण भी आ गए। और रूपों की सिद्धि भी कुछ कुछ दिखाई गई है, दुर्निरूप। इस भाषा को जो है वो अपने नियमों से बहुत ज़्यादा इधर उधर हिलने नहीं देते। ऐसा नहीं है कि कोई भी आकर के कुछ भी कर दे और फिर भाषा का स्वरूप ही बदल जाए। आगे आगे वाले समय में कालक्रम से भाषा का स्वरूप ही परिवर्तित हो जाए, ऐसा नहीं हो सकेगा। क्यों? क्योंकि महाभाष्यकार ने उसके सिद्धांतों को निश्चित कर दिया है विचार विमर्श करके कि इसके सिद्धांत इसी प्रकार के रहेंगे। शिष्टः परिकरबन्धः क्रियते यस्य ग्रंथकारेण। ग्रंथकारेण अर्थात भाष्यकारादिना आक्षेप समाधानादिमुखेन व्याकरणशास्त्र शरीरस्य परिकरबन्धः रक्षाबन्धः क्रियते। अर्थात परिशिष्टः अंशः उपस्थाप्यते। सम्यक्। पुनः एषा श्लोकत्रयी सञ्जाता। अग्रे अस्माकं
सूत्रं वर्तते अथ शब्दानुशासनम्। अथ शब्दानुशासनम् इत्यस्य सामान्येन अर्थः वर्तते इदानीं शब्दानुशासनं नाम शास्त्रम् अधिक्रियते। इदानीं व्याख्यानाय शब्दानुशासनं शास्त्रम् अर्थात् व्याकरणशास्त्रम् अधिक्रियते। पुनः तत्र प्रश्नो भवति केषां शब्दानाम् अनुशासनं करिष्यते अत्र? तर्हि उच्यते लौकिकानां वैदिकानां च। अयं प्रश्नः कुतः समागतः? यतः पाणिनिव्याकरणतः प्राग् यानि व्याकरणशास्त्राणि आसन्, पुनः तत्र बहुषु शास्त्रेषु केवलं लौकिकानां शब्दानां व्याकरणविषये चर्चा क्रियते स्म। पुनश्च बहवः ग्रन्थाः एतादृशाः अपि आसन् यत्र केवलं वैदिकानां शब्दानां चर्चा भवति स्म। इति कृत्वा एव प्रश्नः अत्र समुत्पन्नः, केषां शब्दानाम् अनुशासनं करिष्यते? तर्हि अत्र समाधानं क्रियते अस्माभिस्तु, अस्माभिः अर्थात् महर्षिपाणिनिना अत्र उभयेषामेव शब्दानां लौकिकानां वैदिकानां च अनुशासनं कृतमस्ति। तर्हि आचार्यपरम्परया सम्प्रदायपरम्परया वयमपि तथैव करिष्यामः। केषां शब्दानाम् अनुशासनं? तर्हि लौकिकानां वैदिकानां च। कथम् अनुशासनं करिष्यते? यतः अनुशासनं तु न शक्यते, शब्दराशिः तु अनन्ता वर्तते। शब्दराशिः अनन्ता वर्तते। यदि हि एकमेकं पदम् अभिधास्यामः, एकस्य पदस्य वयं ज्ञानं कारयामः, तर्हि महाभाष्ये इदानीम् अग्रे वयम् आख्यानं पठिष्यामः एव। बृहस्पतिरपि इन्द्राय शब्दपारायणं प्रोक्तुं न अर्हति स्म। सम्यक्। पुनः तेषां तु देवत्वं वर्तते, पुनः तेषां तु आयुष्यं बहु दीर्घकालिकं भवति। मनुष्यस्य आयुष्यं तु अतीव अल्पकालिकम् अस्ति। पुनः यदा ते एव प्रतिपदं शब्दानां पारायणे समर्थाः न अभूवन्, तर्हि पुनः अस्माकं तु का एव कथा इति कृत्वा प्रश्नः, कथम् अनुशासनं करिष्यते? तर्हि तत्र समाधीयते, वयं तु एवम् अतिविस्तररूपेण नैव पदानां ज्ञानं कर्तुं कारयितुं च अर्हामः इति कृत्वा वयं संक्षिप्तं किञ्चित् उपायं समाश्रयेम। पुनः स उपायः कः? तत्र उच्यते प्रकृत्यादिविभागकल्पनया सामान्यविशेषवता लक्षणेन। प्रकृत्यादिविभागकल्पनया आदिशब्देन प्रत्ययः उपसर्गः, अपि च प्रत्ययमध्ये बहु किञ्चित् आगच्छति। ये केचन अपि कृत्यसंज्ञकाः, कृत्संज्ञकाः, तिङन्ताः, तिङ् इत्यादयः प्रत्ययाः सन्ति, सुबादयः सन्ति। ते सर्वे एव प्रत्यय इति शब्देन गृहीताः भवन्ति। तर्हि प्रकृतिः प्रत्ययाः, प्रकृतयः प्रत्ययाः, उपसर्गाः, निपाताः, आगमाः, लोपादयः अपि सन्ति, पुनः कार्याणि। पुनः प्रकृत्यादिविभागकल्पनया अस्माभिः प्रकृत्यादिविभागानां कल्पना करिष्यते, अपि च लक्षणानाम् उभयथा कल्पना करिष्यते। कानिचन लक्षणानि सामान्यलक्षणानि भविष्यन्ति, अपि च कानिचन लक्षणानि विशेषलक्षणानि भविष्यन्ति। अर्थात् अपवादसूत्राणि च उत्सर्गसूत्राणि च भविष्यन्ति अस्मिन् शास्त्रे। तद्विधिना पुनः अस्माभिः पदानां ज्ञानं करिष्यते, कारयिष्यते च। सम्यक्। अत्र उपायद्वयमुक्तं। किम्?
अस्माभिः सामान्यलक्षणानि करिष्यन्ते, विशेषलक्षणानि च करिष्यन्ते। अपि च प्रकृत्यादि विभागकल्पनापि करिष्यते। यदि प्रकृत्यादि विभागकल्पना न स्यात् तर्हि सामान्यसूत्राणां प्रणयनम् अथवा विशेषसूत्राणां प्रणयनमेव न भवितुम् अर्हति। शब्दानां तु अस्माभिः काल्पनिकः विभागः कर्तव्यः एव भविष्यति। तदैव पुनः व्याकरणशास्त्रस्य कल्पना भवितुम् अर्हति। यदि पदानां विभागः एव न वर्तते, एकस्मिन्नपि पदे यानि अवान्तरपदानि सन्ति तेषां यदि कल्पना न क्रियते तर्हि पुनः व्याकरणशास्त्रस्य पुनः नैव कल्पना भवितुम् अर्हति। एतत् ज्ञायते? नहीं भाई, जैसे राम आदि शब्द हैं, रामः, भागः, त्यागः आदि। व्याकरण शास्त्र से क्या करते हो आप? अगर प्रकृति प्रत्यय की कल्पना ना हो तो आपकी अष्टाध्यायी बन सकेगी? अष्टाध्यायी में क्या है? इस धातु से ये प्रत्यय हो के ये नया शब्द बन जाता है, या इस शब्द से ये नया प्रत्यय हो के ये नया शब्द बन जाता है। मुख्य तो यही है ना, तृतीय चतुर्थ पंचम अध्याय। बाकी अन्य तो उनके सहायक हैं। प्रथम अध्याय, द्वितीय, चलिए द्वितीय में समास आ जाते हैं आपके। प्रथम अध्याय, षष्ठ अध्याय, सप्तम अष्टम अध्याय तो कार्यों में सहायता करते हैं। शब्द बनाने वाले सूत्र तो आपके मुख्यतः तृतीय चतुर्थ पंचम अध्यायों में हैं, है ना। और वहाँ पे आप कृदंत तद्धितांत शब्द बनाते हैं प्रायः करके, या नाम धातु आदियों से शब्द बनाते हैं। तो वो सारे के सारे शब्द आप थोड़ा सा विचार करके देखें। यदि प्रकृति प्रत्यय विभाग ना हो तो व्याकरण शास्त्र है ही नहीं फिर, है ना। तो व्याकरण शास्त्र के लिए दोनों ही आवश्यक हैं। प्रकृति प्रत्यादियों का विभाग, एक ही पद है, भाग है, एक पद है, उसमें भी अवान्तर पद है ना। धातु को भी पद कहा जाता है। एक तो आपकी जो सुप्तिङन्तम पदम पद संज्ञा है वो एक अलग है, और पद में भी जो अवान्तर भाग होते हैं जिनके द्वारा किसी न किसी अर्थ का ज्ञान होता है उनको भी पद कहते हैं, है ना। पद्यते गम्यते अर्थः अनेनैति पदम, जिसके द्वारा अर्थ को जाना जाए या अर्थ को जनाया जाए। पद्यते गम्यते अर्थो अनेनैति पदम। तो अवान्तर पद होते हैं। अवान्तर पदों की एक पद में भी अवान्तर पदों की कल्पना की जाती है व्याकरण शास्त्र के प्रणयन के लिए। और फिर विभाग कल्पना करते हुए फिर सामान्य वाला लक्षण और विशेष वाला लक्षण, सामान्य धर्मों का अनुगमन करने वाले कुछ सूत्र बनाए जाते हैं और विशेष धर्मों का अनुगमन करने वाले कुछ सूत्र बना दिए जाते हैं। उनके द्वारा हम शब्दों का अनुशासन करेंगे। एक एक करके तो पद पारायण कराना तो संभव नहीं है, तो इसलिए हम विभाग कल्पना करेंगे पदों में, अवान्तर विभाग की कल्पना करेंगे और फिर सामान्य धर्म वाले विशेष धर्म वाले लक्षण अर्थात सूत्र बना देंगे। उसके द्वारा हम सारी की सारी शब्द राशि का अनुशासन करेंगे। ठीक है, अस्तु। अथ किमर्थो वर्णानाम उपदेशः। अब प्रश्न है आगे अग्रिम सूत्रों के बारे में। अग्रिम 14 जो प्रत्याहार सूत्र है ना, उनके बारे में ये प्रश्न किया जा रहा है। अग्रे अ इ उन् ऋ ऋक् इत्यादयः योगाः सन्ति, 14 योगाः। पुनः तेषु योगेषु वर्णानाम उपदेशः वर्तते। किं वर्तते? वर्णानाम् अ इ उ ऋ ऋ इत्यादीनां वर्णानाम् उपदेशः वर्तते। पुनः अयं जिज्ञासुः पृच्छति, यः इदानीं व्याकरणशास्त्रस्य अध्ययने प्रवृत्तः यः अध्येता स नूनं वर्णमालां तु जानाति एव पूर्वतः, है ना। यतः वर्णमालायाः ज्ञानं तु अति प्रारंभिक अवस्थायामेव कार्यते। बालाः जानन्ति सम्यक् रूपेण। पुनः यदा जानन्ति एव वर्णान् बालाः, ये व्याकरणं
ये व्याकरणं मध्येतुमिदानीं प्रवृत्ताः ते पूर्वतः एव वर्णान् जानन्ति, तेषां वर्णज्ञानं वर्तते। जो 10वीं कक्षा में बच्चा पढ़ने आता है, आप उसको क ख ग नहीं सिखाना शुरू करते ना, तो व्याकरण पढ़ने के लिए जो आ रहे हैं और उनको आप अ ई उ सिखा रहे हो, तो इसलिए प्रश्न कर रहे हैं कि क्यों सिखा रहे हो? अथ किमर्थो वर्णानाम उपदेशः, यहाँ वर्णों का उपदेश करने की क्या आवश्यकता हो गई? तो उसका उत्तर दे रहे हैं कि ये वर्ण ज्ञान के लिए नहीं है। हमें भी पता है कि जो व्याकरण पढ़ने आ रहे हैं उनको वर्ण ज्ञान है, तो वर्ण ज्ञान के लिए ये वर्णों का उपदेश नहीं है। वर्ण ज्ञानार्थम नैव अयम वर्णानाम उपदेशः। पुनः किं हेतुकः अयं वर्णानाम् उपदेशः? तर्हि तत्रोच्यते प्रत्याहारार्थः। वयम् अस्मिन् शास्त्रे अग्रे लघुसंज्ञानां प्रयोगं करिष्यामः। लघुसंज्ञानां बह्वीनां लघुसंज्ञानां प्रयोगं वयम् अग्रे करिष्यामः। पुनः तासु संज्ञासु मध्ये प्रत्याहारसंज्ञाः अपि वर्तन्ते।